श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 54 सर्गः। तथा ब्रुवति तारेतु ताराधिपतिवच्चसि अथ मेने हृतं राज्यं हनुमानङ्गदेन तत्। बुद्ध्या ह्यष्टाङ्गया युक्तं चतुर्बलसमन्वितं 14 गुणं मेने हनुमान् वालिनः सुतम्। आपूर्यमाणं शश्वच्च तेजोबलपराक्रमैः शशिनं शुक्लपक्षादौ वर्धमानमिव श्रिया। बृहस्पतिसमं बुद्ध्या विक्रमे सदृशं पितुः शुश्रूषमाणं तारस्य शुक्रस्येव पुरन्दरम्। भर्तुरर्धे परिश्रान्तं सर्वशास्त्रविशारदः अभिसन्धातुमारेभे हनुमानङ्गदं ततः। स चतुर्णामुपायानां तृतीयमुपवर्णयन् भेदयामास तान् सर्वान् वानरान् वाक्यसम्पदा। तेषु सर्वेषु भिन्नेषु ततो भीषयदङ्गदम् भीषणैर्विविधैर्वाक्यैः कोपोपायसमन्वितैः। त्वं समर्थतरः पित्रा युद्धे तारेय वै ध्रुवम्। दृढं धारयितुं शक्तः कपिराज्यं यथा पिता। नित्यमस्थिरचित्ता हि कपयो हरिपुङ्गवा नाज्ञाप्यं विसहिष्यन्ति पुत्रदारं विना त्वया। त्वां न ते ह्यनुयुञ्जेयुः प्रत्यक्षं प्रवदामि ते यथायं जाम्बवान् नीलः सुहोत्रश्च महाकपिः। न ह्यहं ते इमे सर्वे सामदानादिभिर्गुणैः दण्डेन न त्वया शक्याः सुग्रीवादपकर्षितम्। विगृह्यासनमप्याहुः दुर्बलेन बलीयसा आत्मरक्षाकरात् तस्मात् न विगृह्णीत दुर्बलः। याञ्चे मां मन्यसे धात्रीम् एतद्बिलमिति श्रुतम् एतल्लक्ष्मणबाणानाम् ईषत्कार्यं विदारणम्। स्वल्पं हि कृतमिन्द्रेण क्षिपता ह्यशनिं पुरा लक्ष्मणो निशितैर्बाणैः भिन्द्यात् पत्रपुटं यथा। लक्ष्मणस्य च नाराचाः बहवः सन्ति तद्विधाः वज्राशनिसमस्पर्शाः गिरीणामपि दारकाः। अवस्थाने यदैव त्वम् आशिष्यसि परन्तप तदैव हरयः सर्वे त्यक्ष्यन्ति कृतनिश्चयाः। स्मरन्तः पुत्रदाराणाम् नित्योद्विग्ना बुभुक्षिताः खेदिता दुःखशय्याभिः त्वां करिष्यन्ति पृष्ठतः।
स त्वं हीनः सुहृद्भिश्च हितकामैश्च बन्धुभिः तृणादपि भृशोद्विग्नः स्पन्दमानाद् भविष्यसि अत्युग्रवेगा निशिताः घोरा लक्ष्मणसायकाः अपावृत्तं जिघांसन्तः महावेगा दुरासदाः अस्माभिस्तु गतं सार्धं विनीतवदुपस्थितम् आनुपूर्व्यात्तु सुग्रीवः राज्ये त्वां स्थापयिष्यति धर्मराजः पितृव्यस्ते प्रीतिकामो दृढौ व्रतः शुचिः सत्यप्रतिज्ञश्च स त्वां जातु न नाशयेत् प्रियकामश्च ते मातुः तदर्थं चास्य जीवितम् तस्यापत्यं च नास्त्यन्यत् तस्मादङ्गद गम्यताम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 54 सर्गः।